श्री जगद्गुरु श्रृंगेरी श्री चंद्रशेखर भारती स्वामी अनुग्रहीता क्रिया लक्ष्म्यावल्या सुरप्रुतनया लिंगित तनु मयूरारूढ़ोयं शिववदन पंकेरुहरविः षोडाश्यो भक्तानामचल हृदि वासं प्रतनवा इति मां बुद्धिं द्रागचल निलयः संजनयति स्मितन्यकृतेन्दु प्रभाकुंद पुष्पं सीता भ्रागरु प्रष्ट गंधानुलिप्तं श्रिताशेषलोकेष्टदानामरद्रुं सदा षण्मुखं भावये हृत्सरोजे शरीरेन्द्रियादावहं भावजातान् षडुर्मूर्विकारां च शत्रून् निहन्तुं नतानां दधेयस्तमाशाव्यषट्कं सदा षण्मुखं भावये हृत्सरोजे अपर्णाख्यवल्ली समाश्लेषयोगात् पुरास्तानुतो योजनिष्ठामराद्धं विशाखं नगे वल्लिकालिंगितं तं सदा षण्मुखं भावये हृत्सरोजे गुकारेण वाच्यं तमो बाह्यमन्तः स्वदेहाभयाज्ञानदानेन हन्ति ययेनं गुहं वेदशीर्षैकमेयं सदा षण्मुखं भावये हृत्सरोजे यतः कर्म मार्गो भुवि ख्यापितस्तौ स्वनृत्ये निमित्तस्य हेतु विदित्वा वहच्चादरान् मेघनादानुलासी सदा षण्मुखं भावये हृत्सरोजे कृपावारिराशिर्नृणामास्तिकत्वं दृढं कर्तुमद्यापि यक्कुक्कुटादीन् भृशं पाचितान् जीवयन् राजते तौ सदा षण्मुखं भावये हृत्सरोजे भुजङ्गप्रयातेन वृत्तेन कृप्तां स्तुतिं षण्मुखस्यादराद्ये पठन्ति सुपुत्रायुरारोग्यसम्पद्विशिष्टान् करोत्येव तान् षण्मुखः सद्विदग्र्यान् इति श्रीजगद्गुरु श्रीशृङ्गेरी पीठाधिप श्री चंद्रशेखर भारती श्रीपादैः विरचिता षण्मुख भुजंग स्तुतिः समाप्ता। श्री जगद्गुरु श्रृंगेरी श्री चंद्रशेखर भारती स्वामी अनुग्रहीता क्रिया लक्ष्म्यावल्या सुरप्रुतनया लिंगित तनु मयूरारूढ़ोयं शिववदन पंकेरुहरविः षोडाश्यो भक्तानामचल हृदि वासं प्रतनवा इति मां बुद्धिं द्रागचल निलयः संजनयति स्मितन्यकृतेन्दु प्रभाकुंद पुष्पं सीता भ्रागरु प्रष्ट गंधानुलिप्तं
धृताशेषलोकेष्टदानामरद्रुं सदा षण्मुखं भावये हृत्सरोजे शरीरेन्द्रियादावहं भावजातान् षडुर्मूर्विकारां च शत्रून् निहन्तुम् नतानां दधेयस्तमाशाव्यशर्कं सदा षण्मुखं भावये हृत्सरोजे अपर्णाख्यवल्ली समाश्लेषयोगात् पुरास्तानुतो योजनिष्ठामराद्धम् विशाखं नगे वल्लिकालिङ्गितं तं सदा षण्मुखं भावये हृत्सरोजे गुकारेण वाच्यं तमो बाह्यमन्तः स्वदेहाभयाज्ञानदानेन हन्ति ययेनं गुहं वेदशीर्षैकमेयं सदा षण्मुखं भावये हृत्सरोजे यतः कर्म मार्गो भुवि ख्यापितस्तौ स्वनृत्ये निमित्तस्य हेतु विदित्वा वहच्चादरान् मेघनादानुलासी सदा षण्मुखं भावये हृत्सरोजे कृपावारिराशिन्नृणामास्तिकत्वं दृढं कर्तुमद्यापि यः कुक्कुटादीन् भृशं पाचितान् जीवयन् राजते तौ सदा षण्मुखं भावये हृत्सरोजे भुजङ्गप्रयातेन वृत्तेन कृप्तां स्तुतिं षण्मुखस्यादराद्ये पठन्ति सुपुत्रायुरारोग्यसम्पद्विशिष्टान् करोत्येव तान् षण्मुखः सद्विदग्र्यान् इति श्रीजगद्गुरु श्रीशृङ्गेरीपीठाधिप श्री चंद्रशेखर भारती श्रीपादैः विरचिता षण्मुख भुजंगस्तुतिः समाप्ता।